शास्त्रं कषायात्त वस्त्रं दयानन्दरूपं मदाचार्यमीडे परब्रह्मनिष्ठं स्वतो धर्मनिष्ठं अहिंसैकनिष्ठं स्वशिष्ये सुजुस्तं यतीनां वरिष्ठं गुरुणां गरिष्ठं दयानन्दरूपं मदाचार्यमीडे सुशास्त्रे चरन्तं सदा सञ्चरन्तं जनान् बोधयन्तं भवदूतरन्तं मतां स्थापयन्तं गुरुं पूजयन्तं दयानन्दरूपं मदाचार्यमीडे कलानां प्रचारं दधानां विनम्रं स्वयं ग्रन्थकारं सतामानितारं नमत्तापहारं स्वयं निर्विकारं दयानन्दरूपं मदाचार्यमीडे सदा शान्तमूर्तिं सदा क्षान्तिमूर्तिं सदा दान्तिमूर्तिं सदा सत्यमूर्तिं प्रमाणप्रवृत्तिं दिशन्तं सुकीर्तिं दयानन्दरूपं मदाचार्यमीडे इदं पञ्चकम्य पठेत् शुद्धचित्त सदा मोक्षमार्गे नितान्तं प्रवृत्त प्रसादात् स शास्तुर्भवे ज्ञानयुक्त स जीवन् मृतो वा भवे नित्यमुक्त दयानन्दरूपं मदाचार्यमीडे दयानन्दरूपं मदाचार्यमीडे दयानन्दरूपं मदाचार्यमीडे दयानन्दरूपं मदाचार्यमीडे दयानन्दरूपं मदाचार्यमीडे दयानन्दरूपं मदाचार्यमीडे।